विन्देयं कामस्वं वरुदाना पूर्वामृतमध्यामस्तिनाद प्रबोधिनी श्रियं देवे मुपाप्ते स्वेमा देवीं जुददाम् सोऽस्मितामिरण्यप्राकारामार्द्राञ्जलन्तीं दृष्टां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहापभये श्रियां चन्द्रां प्रभासां यतताज्ज्वलन्तीं श्रियं लोके देवयुष्टावदानां पद्मनेमिं शरणमहं प्रपद्ये लक्ष्मीर्मेण स्यतां तां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसानुदन्ता मायान्तरायास्य माया लक्ष्मी तुमां देवजगः कीर्तिश्चमणिनाशः प्रातुर्भवतास्मिन् कृत्यवृत्तिं ददातु मे प्रतिभाषावरां ज्येष्ठावलक्ष्मी नाशयाम्यः अभादिमसमृद्धिं च सर्वान् मे गृहान् गन्धद्वारान् दुरादर्शा नित्यपुष्टां वरेषणे